विष्णुपुराणं चतुर्थांशः एकविंशोऽध्यायः भावी नृपतीनां विवरणम्। श्रीपराशर उवाच, अतः परं भविष्यानहं भूपालान् कीर्तयिष्यामि। योऽयं साम्प्रतम् अवनीपति परीक्षितस्यापि जनमे जयश्रुतस्येनोग्रसेन भीमसेनाश्चत्वारः पुत्रा भविष्यन्ति। जनमे जयस्यापेशतानीको भविष्यति। योऽसौ याज्ञवल्क्यात्वेधमधीत्य कृपादस्त्राम्यवाप्य विषमविषयविरक्तचित्तवृत्तिश्च शौनकोपदेशादात्मज्ञानप्रवीण परं निर्वाणमवाप्स्यति। शतानि कादश्वमेधदत्तो भविता, तस्मादप्यच्चदेशीम कृष्णः। अदेशीम कृष्णानिचक्नुः यो गङ्गयापहृते हस्तिनपुरे कौशाम्ब्यां निवत्स्यति। तस्याप्युष्मपुत्रो भवीत, उष्णाद्विचित्ररथः ततशुचिरथः। तस्माद्वृष्णिमांस्तत सुषेणस्तस्यापि सुनीत सुनीथान्नृपचक्षुस्तस्मादपि सुखिबलस्तस्य च पारिप्लवस्ततश्च सुनयस्तस्यापि मेधाविनो रिपुञ्जयस्त ततोर्वस्तस्माच्च निग्मस्तस्माद्बृहद्रथ बृहद्रथात्वसुदासः। ततो परशतनीकः तस्माच्चोदयन उदयनाद्विहीनरस्ततश्च दण्डपाणिस्ततो निमित्तः। तस्माच्च क्षेमकः अत्रायं श्लोकः। ब्रह्मक्षत्रस्य योयोनेर्वर्षं शोधे वर्षे सत्कृतः क्षेमकं प्राप्य राजानं संस्थानं प्राप्यते कलो। क्षेमकं प्राप्य राजानं संस्थानं प्राप्यते कलो। इति श्रीविष्णुपुराणे चतुर्थांशे एकविंशोऽध्यायः।